ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्थसन्नमध्यायेत्सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुरुवे तर्कसङ्ग्रहदीपिकां वन्दे गुरुं शिवं साम्बं दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देद् गुरुसमानताम्। इदानीं शब्दपरिच्छेदः आरभ्यते। शब्दं लक्षयति आप्तेति, आप्तवाक्यं शब्दः इत्युक्तं। ततः प्राग् व्याख्याने तत्र उपमाननिरूपणानन्तरं शब्दस्य निरूपणे कापि सङ्गतिरस्ति वा, यथा वा प्रत्यक्षानुमित्योः उपजीव्योपजीविकभावनम् तत्र प्रसङ्गसङ्गतिः उक्ता, एवं पूर्वञ्च अवसरसङ्गतिः नाम अनुमाननिरूपणोत्तरम् उपमानस्य निरूपणे अवसरसङ्गतिरुक्ता, इदानीम् उपजीव्योपजीवकभावः इति अपि उच्यते अत्र। नाम उपजीव्योपजीवकभावः यथा इदानीं प्रत्यक्ष अनुमित्योरपि उपजीव्योपजीवकभावः अस्ति इति वक्तुं शक्यते। इदानीम् अत्र उपजीव्योपजीवकभावः अस्ति इति वक्तव्यं, तत् कथं भवति इति अत्र विचार्यते। उपजीव्योपजीवकत्वसङ्गत्या शब्दं निरूपयति इत्यर्थः, शब्दं लक्षयति। उपजीव्य उपजीवकत्वसङ्गत्या इत्युक्तम्। उपजीव्य उपजीवकत्वं नाम इदं वस्तुगत्या उपजीव्यम् इति कार्यम् इतिवद् भाति, उपजीवकम् इति कारणम् इतिवद् भाति, किन्तु अत्र विपरीतमेव अस्ति। उपजीव्यमेव प्रयोजकम्, उपजीवकञ्च भवति प्रयोज्यम्। नाम यदाधारेण नाम यदाश्रित्य वा यत्किञ्चित् भवति, तत्र यदाश्रित्य भवति तत् उपजीव्यम् इत्युच्यते, यच्च भवति तदाधारेण तच्च उपजीवकम् इत्युच्यते। यथा प्रत्यक्षम् उपजीव्य अनुमितिर्भवति इत्युच्यते। प्रत्यक्षम् उपजीव्य इत्यस्य कोऽर्थः तत्र इत्युक्तौ प्रत्यक्षं तत्र प्रागपेक्षते, कस्य इत्युक्तौ हेतुप्रत्यक्षम् अपेक्षते इत्यतः हेतुप्रत्यक्षम् अपेक्ष्य यदा अनुमितिर्भवति तदा उपजीव्यं तत्र हेतुज्ञानं हेतुप्रत्यक्षम्, अतः प्रत्यक्षम् उपजीव्य उपजीवकं भवति अनुमितिः। तथा प्रकृते उपमानम् उपजीव्य शब्दः भवति इति वक्तव्यं, शाब्दबोधो वा शब्दः एव भवति इति वक्तव्यं, यतः अत्र प्रमाणनिरूपणमेव इत्यतः उपमानरूपप्रमाणम् उपजीव्य शब्दरूपप्रमाणं भवति अथवा शब्दज्ञानरूपं प्रमाणं भवति इति वक्तव्यं। किन्तु तत् सम्भवति वा इत्युक्तौ आपाततः पश्यामश्चेत् न सम्भवति इति उच्यते। अत्र ज्ञायमानशब्दस्य शब्दप्रमाणतया शब्दे उपमानोपजीवकत्व अभावात् उपमिति शाब्दबोधरूप फलयोः सङ्गतिर्बोध्या इति। अत्र शब्दः नाम ज्ञायमानशब्दः प्रमाणं, शब्दज्ञानं प्रमाणमिति एकः पक्षः, ज्ञायमानशब्दः प्रमाणमिति प्राचीनपक्षः। इदानीं शब्दस्य ज्ञायमानस्य नाम ज्ञानविषयीभूतस्य शब्दस्य उपमान अपेक्षा अस्ति वा न वा इत्युक्तौ, उपमानं किं रूपम् इत्युक्तं तत्र उपमानं तत्र किम् अतिदेशवाक्यार्थ न न किं दर्शनं पुरोवर्ति नाम सादृश्यदर्शनं तत्र उपमानमित्युक्तं। तर्हि सादृश्यदर्शनस्य शब्दस्य च तत्र किमपि सम्बन्धः न भाति, अतः सादृश्यदर्शनं विनापि शब्दः ज्ञायमानः भवितुमर्हति इति अस्ति। अतः एतदपेक्षेव तद्भवति इति नियमः नास्ति इत्यतः इदं सम्भवति वा न वा इति चेत् न सम्भवति एव। तथापि तदेव उच्यते, अत्र ज्ञायमानशब्दस्य शब्दप्रमाणतया नाम ज्ञायमानशब्दः एव प्रमाणमित्यभिप्रेतं, तस्य शब्दे च तस्मिन् च शब्दे उपमानोपजीवकत्वाभावात् नाम स च शब्दः उपमानम् उपजीव्य न भवति इति, अयम् उपजीवकः न शब्दः न उपजीवकः नाम उपमाननिष्ठ उपजीव्यतानिरूपितोपजीवकता शब्दे नास्ति। तर्हि उपमानोपजीवकत्वाभावात् उपमिति शाब्दबोधयो रूपफलयोः सङ्गतिः नाम उपमिति शाब्दबोधयोः उपजीव्योपजीवकभावसङ्गतिरस्ति इत्युच्यते। कथम्? उपमितिर्नाम का इत्युक्तौ अयम् गवयपदवाच्यः अथवा गवयः गवयपदवाच्यः इति वाच्यत्वज्ञानं खलु। तर्हि वाच्यत्वज्ञानं किं रूपं? शक्तिज्ञानात्मकं सञ्जातम्। तर्हि शब्दज्ञानस्य शाब्दबोधस्य च अनयोः द्वयोर्मध्ये उपजीव्योपजीवकभावः अस्ति वा इत्युक्तौ सम्भवति, यतः शक्तिज्ञानं विना शाब्दबोधः न सम्भवति कस्माच्चिदपि पदात्। तर्हि शक्तिज्ञानमुपजीव्य शाब्दबोधो भवति इति वक्तुं शक्यते। तर्हि उपमितिः शक्तिज्ञानात्मिका इदानीं
ताम उपजीव्य शाब्दबोध रूप शाब्द फलम भवति इत्यतः फलयोः नाम उपमान शब्दयोः ये फले शाब उपमिति शाब्दबोध रूपे तयोर मध्ये उपजीव्योपजीवक भावः अस्ति अतः तयोर मध्ये संगतिः अस्ति उपजीव्योपजीवक भाव संगतिरस्ति बोध्या इत्युच्यते तथा हि तदेव निरूपयते शक्ति परिच्छित्ति रूपा उपमितिः शक्ति परिच्छित्ति रूपा नाम किं शक्ति ज्ञानात्मिका उपमितिः इत्युक्तम् शक्ति ज्ञानात्मिका उपमितिः तस्याश्च शाब्दबोध उपजीव्यत्वेन शक्तिज्ञा शाब्दबोधोपजीव्यत्वेन नाम इदम् उपजीव्य तद्भवति तथा इदम् उपजीव्यं शक्तिज्ञानम् उपजीव्यं तस्य शाब्दबोध निरूपितोपजीव्यत्वेन फलयोः उपजीव्योपजीवक सम्भवः तादृश संगतेश्च फलनिष्ठत्वेपि तर्हि इदानीं फलयोः नाम एतत् प्रमाणजन्ययोः फलयोः प्रमयोः अस्ति उपजीव्योपजीवकभावश्चेत् तर्हि तत्र परम्परया कारणयोः अपि निरूपयितुं शक्यते खलु इति वदन्ति फलनिष्ठत्वेपि स्वाश्रयकारणात्मकपरम्परासम्बन्धम् श्वाश्रयत्वसम्बन्धेन फलयोः साक्षात् उपजीव्योपजीवकभावे स्वाश्रयत्वसम्बन्धेन तत्कारणयोरपि उपजीव्योपजीवकभावः सङ्गतिस्सम्भवति इत्युच्यते स्वाश्रयात्मक कारणात्म स्वाश्रयात्मक परंपरा संबंधेन करणनिष्ठत्वात् करणयोः अनंतर अभिधान प्रयोजकत्वं अप्रयोजकत्वं इति एतावता निरूपितम् अतः इदानीं किं जातं फलयोः उपजीव्योपजीवक भावः अस्ति इति परंपरया स्वाश्रयात्मक परंपरा संबंधेन करणयोरपि शब्द उपमान रूपयोः अपि उपजीव्योपजीवक भावः यद्यपि साक्षात् नास्ति तथापि परंपरया अस्ति इत्युक्तम् शब्दज्ञानस्य प्रमाणत्वाङ्गीकर्तृ नवीनपते तर्हि एतावत्पर्यन्तं ज्ञायमानशब्दः इति प्राचीनमतम् अनुरुध्य उपपादितं तर्हि शब्दज्ञानं कारणं न तु शब्दः ज्ञायमानशब्दः इत्यये नवीनमते तु उपमितेः शक्तपदविषयकत्वेन उपमितिः शक्तपदविषयिणी एवं खलु शक्तपदविषयिणी नाम गवयः गवयपदवाच्यः इत्यत्र गवयपदमस्ति तर्हि तत्पदं वाच्यत्वम् गवये अस्ति पदार्थे अस्ति इत्युक्तौ इदं शक्तम् इति जातं शक्तपदविषयिणी इदानीम् उपमितिः सञ्जाता विषयकत्वेन शब्दप्रमाणतया तत्र उपमानजन्यत्वस्य अक्षततया स्वरूपयोरपि सङ्गतिरिति मन्तव्यम् तदेव उच्यते तत्र शब्दप्रमाणतया तत्र उपमानजन्यत्वं तत्र कुत्र उपमितौ अस्ति इत्यतः तत्र पुनः उपजीव्योपजीवकभावः सङ्गच्छते इति स्वरूपयोरपि तयोः उपमानशब्दज्ञानयोः उपजीव्योपजीवकभावः अस्ति शब्दज्ञानेन विना तत्र न भवति इत्यतः तत्र अपि उपजीव्योपजीवकभावः अस्ति इत्युच्यते तत्र मूले आप्तवाक्यं शब्दः इत्युक्तम् आप्तवाक्यं शब्दः इति लक्ष्यनिर्देशः प्रमाणशब्दः इत्यर्थः शब्दः नाम कीदृशशब्दः इत्युक्तौ प्रामाणिकः अप्रामाणिकः इति द्वेधापि भवितुमर्हति इत्युक्तौ तत्र न तथा न अत्र प्रामाणिकः एव शब्दः आप्तवाक्यमित्यनेन अभिप्रेतम् इति प्रमाणभूतः शब्दः सः आप्तवाक्यम् इति लक्षणं भवति हि भवति कथं भवति कुत्र इत्युक्तौ पयसा सिञ्चति इत्यादि शब्दः आप्तोक्तवाक्यं पयसा सिञ्चति जलेन सिञ्चति इत्यादि शब्दः आप्तवाक्यं प्रमाणवाक्यं भवितुमर्हति न तु वह्निना सिञ्चति इत्यादिशब्दः इत्यादि शब्दः नैव भवितुमर्हति किमर्थं तदुच्चारणकर्तुः यथार्थवक्तुर्रूपत्वाभावाद् यः वक्ता वह्निना सिञ्चति इति शब्दप्रयोगं करोति तस्य यथार्थज्ञानं तस्मिन् विषये नास्ति इति वह्निना सिञ्चति इति प्रयोगेणैव ज्ञायते तर्हि यथार्थवक्ता एव खलु आप्तः तर्हि यथार्थज्ञानं यस्य अस्ति स एव यथार्थं वक्ति तर्हि यः एतादृश अप्रामाणिकवाक्यं प्रयोजयति सः आप्तः न इत्यतः तेन प्रयुक्तं वाक्यं न हि शब्दप्रमाणरूपं नाम प्रमाणशब्दरूपं न भवितुमर्हति अप्रमाणात्मकं भवितुमर्हति प्रकृतवाक्यार्थगोचर यथार्थज्ञानजन्यवाक्यं प्रमाणशब्दः इति तु वाक्यज्ञान हा
ज्ञानं पश्यतु प्रकृत वाक्यार्थ गोचर यथार्थ ज्ञान जन्य वाक्यं प्रमाण शब्दः इदं किञ्चित् विपरीतमुक्तमं वा इति आदौ भाति किमर्थम् इत्युक्तौ यथार्थ शब्दबोध जनकं खलु वाक्यं तत्र प्रमाणम् इति आपाततः भाति किन्तु अत्र प्राक् इदं स्मर्तव्यं तत्र अर्थं बुद्ध्वा शब्दरचना इति कश्चन नियमः अस्ति यम अर्थं न जानीमः तदर्थ विषयक तदर्थ बोधक शब्द प्रयोग अस्माभिः नैव शक्यते कर्तुं तर्हि किं जातं यथार्थ यद्विषयक शब्द प्रयोग अस्माभिः कर्तव्यः सः शब्दः अथवा तद्वा वाक्यं कीदृशं भवति इत्युक्तौ प्रकृत वाक्यार्थ विषयक गोचर नाम विषयक यथार्थ ज्ञान जन्यं भवति चेदेव तेन वाक्येन पुनः तादृश यथार्थ विषयकः शब्दबोधो भवितुम् अर्हति इत्यतः प्रकृत वाक्यार्थ गोचर नाम प्रकृत वाक्यार्थ विषयक नाम विवक्षित वाक्यार्थ विषयक इत्यर्थः यः अर्थः विवक्षितः वक्तुम् इष्टः तदर्थ विषयक यथार्थ ज्ञानमस्ति चेदेव अस्माभिः शब्दप्रयोगः कर्तुं शक्यते इत्यतः तादृश यथार्थ ज्ञान जन्यं यद्वाक्यं तदेव प्रमाणवाक्यम् इति निष्कृष्टम् अत्र लक्षणम् उक्तं भवति वाक्यप्रयोगे वाक्यार्थज्ञानस्य हेतुत्वात् वाक्यप्रयोगे वाक्यार्थज्ञानं कारणं भवति अर्थं बुद्ध्वा शब्दरचना इति न्यायानुरोधेन इत्यतः वाक्यप्रयोगे वाक्यार्थज्ञानस्य हेतुत्वात् एतादृशलक्षणः लक्षणं सङ्गच्छते तस्य समन्वयो भवति स्मुत स्फुटमेतत् शब्द प्रमाण प्रम शब्दमणौ मीमांसक मत निरासकत्वेन अग्रे मूलम् अवतारयितुं तन्मतसाधारण्येन शक्तिपदार्थमाह दीपिकायां वाक्यं पदलक्षणमाह शक्तमिति अर्थस्मृत्यनुकूल पदपदार्थसम्बन्धशक्तिः अर्थस्मृत्यनुकूलः पदपदार्थसम्बन्धः शक्तिः शक्तेः स्वरूपं किम् अर्थस्मृत्यनुकूलः पदपदार्थसम्बन्धः शक्तिः तर्हि अत्र इदानीं शक्तिः अतिरिक्तपदार्था इति मीमांसकाः सन्ति तेषां तन्मतनिरासस्तु पूर्वमेव आदौ एव कृतमस्ति सा च पदार्थान्तरात् मतमिति मीमांसकाः तन्निरासार्थमाः अस्मात् पदादयमर्थो बोद्धव्य इति ईश्वरसङ्केतशक्तिः केवलं यदि अर्थस्मृत्यनुकूलपदपदार्थसम्बन्धः शक्तिः इत्युच्यते सः सम्बन्धः किं क्लिप्तद्रव्य क्लिप्तपदार्थेष्वन्तर्भूतः उत पदार्थान्तरम् इति चेत् तत्र उभयथापि भवितुमर्हति एवमेव यदि लक्षणमुच्यते अर्थस्मृत्यनुकूलः पदपदार्थसम्बन्धः इत्युच्यते चेत् यैः कार्यजननानुकूलसामर्थ्यं शक्तिरित्युच्यते मीमांसकैः तेषामपि निर्वचनं यत् शक्तेः निर्वचनं कृतं तत्र इदमपि सम्भवति अर्थस्मृत्यनुकूलपदपदार्थसम्बन्धः इति सम्बन्धत्वं सम्भवति इत्यतः आदौ तन्मतसाधारण्येन शक्तिपदार्थमुक्त्वा तस्य निराकरणं पुनः करोति इदं यदि शक्तिः इति एतादृशी शक्तिः अतिरिक्तपदार्थः इति यदि भवद्भिश्चिन्त्यते तथा न किन्तु इयं शक्तिः अस्मात् पदादयमर्थो बोद्धव्यः इति ईश्वर इच्छारूपा इति इच्छायामेव अस्य अन्तर्भावः न तु शक्तिः अतिरिक्तपदार्था किमर्थम् अतिरिक्तपदार्था न भवति इति प्रथमपूर्वमेव तस्य विवरणं दत्तमस्ति पूर्वं अर्थस्मृत्यनुकूलेति अर्थस्मृत्यनुकूलः शाब्दबोधजनक अर्थस्मृत्यनुकूलः इत्यर्थः अर्थस्मृत्यनुकूलः पदपदार्थसम्बन्धः इत्यत्र अर्थस्मृत्यनुकूलः नाम इत्यस्य कः अर्थः अर्थस्मृत्यनुकूलः नाम सा च अर्थस्मृतिः शाब्दबोधजनिका या अर्थस्मृतिः शाब्दबोधजनिका तादृश अर्थस्मृत्यनुकूलः यः पदपदार्थयोर्मध्ये विद्यमानः सम्बन्धः सः शक्तिः इति उच्यते इत्याशयः अर्थस्मृत्यनुकूलः शाब्दबोधजनकार्थस्मृत्यनुकूलः घटादिपद घटादिरूप अर्थयोः सम्बन्धः शक्तिरित्यर्थः इति अनुकूलत्वं नाम किम् इदानीम् अर्थस्मृत्यनुकूलत्वम् अनुकूलत्वं यः प्रयोजकत्वं प्रयोजकत्वं नाम अर्थस्मृति शाब्दबोधजनक अर्थस्मृतिप्रयोजक प्रयोजकः यः पदपदार्थसम्बन्धः
प्रयोजकः इति शब्दः प्रयुक्तः तर्हि प्रयोजकत्वं नाम पुनः किं प्रयोजकत्वं तच्च कारणतावच्छेदक पदपदार्थ सम्बन्धे अप्यस्ति अतः पदपदार्थ सम्बन्धस्य शाब्दबोधजनक स्मृतिजनकत्वाभावेऽपि न क्षतिः इति नाम अत्र कारणत्वम् अर्थस्मृति अनुकूलत्वं नाम प्रयोजकत्वम् इत्युक्तम् अर्थस्मृति नाम प्रयोजकीभूतः इति किमर्थमुक्तं कारणीभूतः पदपदार्थयोः सम्बन्धः इति किमर्थं नोक्तम् इति कदाचित् शङ्का भवेत् अतः अत्र उच्यते प्रयोजकत्वम् इति किमर्थं प्रयुक्तम् इत्युक्तौ प्रयोजकत्वं कारणतावच्छेदकसाधारणं प्रयोजकत्वं भवति नाम कारणतावच्छेदकयोः उभयोर्मध्ये यत्र क्वापि प्रयोजकत्वं भवितुम् अर्हति अतः प्रकृते तथा उक्तं तथा च पदपदार्थ सम्बन्धे कारणतावच्छेदकत्वम् अस्ति नाम पदज्ञानमेव अर्थज्ञानं प्रति अर्थस्मृतिं प्रति कारणं भवति शक्तिज्ञानसहकृतपदज्ञानम् अर्थस्मृतिं प्रति कारणं भवति न तु पदपदार्थयोर्मध्ये सम्बन्धः तथापि एतादृशसम्बन्धः अत्र प्रयोजकीभूतो भवति नाम सहकारि भवितुम् अर्हति प्रयोजकः भवति अतः अस्य प्रयोजके अपि वक्तव्यं नाम तत् साधारणं वक्तव्यम् इत्यतः प्रकृते कारणत्वशब्दस्य प्रयोगः न कृतः किन्तु प्रयोजकत्वशब्दः एव प्रयुक्तः इत्युच्यते अर्थस्मृत्यनुकूलत्वस्य अदृष्टादिसाधारण्यत्वात् विशेष्यम् इति द्वे इति ध्येयं तर्हि अर्थस्मृत्यनुकूलः इत्येव वक्तुं शक्यते खलु पुनः पदपदार्थयोः सम्बन्धः शक्तिः इति किमर्थम् अर्थस्मृत्यनुकूला शक्तिः इत्येव वक्तुं शक्यते खलु इति चेत् अर्थस्मृत्यनुकूलत्वं तत्र अदृष्टादीनामप्यस्ति किमर्थम् अदृष्टादीनां सर्वकारणकार्यत्वं सर्वकार्यकारणत्वमस्ति यत्कार्यं यदृष्टाधीनं तत् तदुपभोगं साक्षात् परम्परया वा जनयत्येव इति पूर्वमपि उक्तमासीत् तर्हि तत्र अदृष्टादौ अपि केवलम् इदं प्रयोजकत्वान्तमुच्यते चेत् तत् सम्भवति इत्यतः तद्वारणार्थं प्रकृते पदपदार्थयोः सम्बन्धः इति पदपदार्थयोः सम्बन्धत्वम् इति यदस्ति तद्विशेष्यं तत्र दत्तम् इति अर्थस्मृत्यनुकूलत्वस्य अदृष्टादिसाधारण्यत्वात् विशेष्यमिति ध्येयं जातं सा च पदार्थान्तरमिति मीमांसकाः पदार्थान्तरमिति तत्तत् पदार्थतावच्छेदक अभावकूटवत् इत्यर्थः नाम पदार्थान्तरमित्यस्य कोऽर्थः तत्तत् यत् पदार्थतावच्छेदकी भूताः ये धर्माः के चेत् धर्माः द्रव्यत्वं गुणत्वं कर्मत्वम् इति एतादृशधर्माणां ये अभावाः तेषाम् अभावानां कूटविशिष्टः अयं पदार्थः इति तेषां पदार्थान्तरमित्यस्य तदेव खलु सप्तपदार्थेषु नान्तर्भवति तदपेक्षया अतिरिक्तमित्युक्तौ तत्र द्रव्यत्वं वा गुणत्वं वा कर्मत्वं वा सामान्यत्वं वा विशेषत्वं वा समवायत्वं वा अभावत्वं वा नास्ति चेदेव तदतिरिक्तपदार्थः तर्हि एतादृश पदार्थतावच्छेदकीभूतधर्म अभावकूटवत्वं यत्र तदेव अत्र पदार्थान्तरमित्यस्य आशयः इत्युच्यते तेन अतिरिक्तपदार्थस्य अन्यमत अप्रसिद्धत्वेऽपि न व्याघातः तदेव उच्यते एतादृशनिर्वचनेन अन्यपदा नाम नैयायिकानां मते अतिरिक्तपदार्थः नास्ति तर्हि किमुक्तं शक्तिः नाम इदं न इयं न अतिरिक्तपदार्थ पदार्थरूपा किन्तु ईश्वरेच्छारूपा अस्मात् पदादयमर्थो बोद्धव्यः इति ईश्वरेच्छारूपा इत्युक्तम् इदानीं न तु पदार्थान्तरम् इति जातम् न च ईश्वरीयज्ञानस्य इच्छायाः कृतेर्वा शक्तिरूपत्वम् इति विनिगमनाविरहात् अतिरिक्तैव शक्तिरिति वाच्यम् इति इदानीम् एतेषां तत्र उपरि का शङ्का इत्युक्तौ इदानीम् ईश्वरेच्छा शक्तिः इत्युक्तं किन्तु ईश्वरस्य इच्छा एव न तस्य किं कृतिरस्ति ईश्वरस्य ज्ञानमस्ति अतः सर्वमपि समानमस्ति तर्हि ईश्वरेच्छा तत्र शक्तिर्वा ईश्वरज्ञानं वा शक्तिः उत ईश्वरकृतिशक्तिः इत्यत्र विनिगमकं किमपि नास्ति नाम एकतरपक्षपातिनी युक्तिः न तत्र दृश्यते इत्यतः
विनिगमका अभावात् अतः अतिरिक्तैव शक्तिर्भवतु यथा नाम मीमांसकैरुच्यते तदेव तैः तेषामेव इयं शङ्का भवति अतिरिक्तैव शक्तिर्भवतु इति चेदुच्यते आधुनिकसङ्केतस्य इच्छारूपतया शक्तेरपि इच्छारूपत्वे सङ्केतज्ञानस्य अनुगतकार्यकारणभावः सम्भवति नान्यथा इत्येवं विनिगमकसम्भवेन इच्छायाः एव शक्तित्वस्वीकारात् इति नाम सम्यगस्ति प्रश्नः तथापि न केवलम् ईश्वरेच्छा एव शक्तिः कदाचित् आधुनिकसङ्केतः अपि शक्तिः इति उच्यते कुत्र इत्युक्तौ इदानीम् एकादशे हनि पिता नाम कुर्यात् इत्यस्ति इदानीम् अस्माकं सर्वे इदानीं प्रत्येकस्यापि नामकरणम् इति किञ्चित् तत्र संस्कारः विशेषः तत्र विद्यते एकादश नाम उत्पत्तेः उत्पत्त्यनन्तरं प्रायः एकादशे दिने तत्र क्रियते तर्हि तत्र शास्त्रं किं वदति इत्युक्तौ तस्मिन् एकादशे दिने यत् नाम नाम अभिप्रैति विवक्षति पिता अनेन नाम्ना मम पुत्रस्य व्यवहारो भवतु इति तत् नामैव तस्य किं भवति वाचकशब्दः भवति तस्मिन् जन्मनि तस्य पुरुषस्य अथवा तस्य जीवस्य तन्नाम वाचकशब्दो भवति इदानीं मम नाम श्रीनिवासः इति मम पितृचरणैः ये मम उत्पत्त्युत्तर उत्तरं तैः निश्चितम् अनेन नाम्ना अस्य व्यवहारः भवेदिति तर्हि यावज्जन्म नाम अस्मिन् जन्मनि मम वाचकशब्दः कः इत्युक्तौ तत्र भवति श्रीनिवासः इति तर्हि किं जातं न केवलम् ईश्वरस्य इच्छा एव शक्तिः किन्तु आधुनिक इच्छा आधुनिकेच्छा नाम इदानीम् अस्मदादीनाम् आधुनिकानाम् इत्याशयः अपि कदाचित् भवति एवमेव शास्त्रेषु पारिभाषिकशब्दाः भवन्ति बहु तत्र अनुभूयते तर्हि इदानीं व्याकरणशास्त्रे नदी इति काचित् संज्ञा नदी नाम वस्तुगत्या तत्र न नदी इति यद् प्रवहति सा तामभिप्रेत्य तत्र नदी इति संज्ञा न भवति किन्तु ईकारान्त ऊकारान्त स्त्रीलिङ्गशब्दानां नदी इति काचित् संज्ञा दीयते तर्हि तत्र तत्र पाणिनीय इच्छा तत्र नियामिका भवति तर्हि तत्र तस्मिन् प्रकरणे तस्मिन् शास्त्रे नदीशब्दस्य ईकारान्त ऊकारान्त स्त्रीलिङ्गशब्दवाचकत्वं तत्र ईश्वर आधुनिकेच्छया तत्र सम्पाद्यते तर्हि एवं रूपेण न केवलम् ईश्वरेच्छा एव शक्तिः किन्तु आधुनिक इच्छा अपि शक्तिः इत्यस्ति अतः अनयोः इच्छात्वेन रूपेण अनुगमः अस्ति तर्हि इच्छात्वेन रूपेण अनयोः अनुगमः सम्भवति अनुगमकस्य इदानीम् एकतर पक्षपातिनी युक्तिः का इत्युक्तौ इच्छात्वम् अनुगत अनुगमकः धर्मः तेन अनुगत धर्म पुरस्कारेण कार्यकारणभावः शाब्दबोध शक्तिज्ञानयोः कार्यकारणभावः तत्र उपपादयितुं शक्यते इति इदमेव इयमेव तत्र एकतर पक्षपातिनी युक्तिः इत्यतः विनिगमकाभावात् पदार्थान्तरं भवतु इति पूर्वोक्तशङ्का नैव सङ्गच्छते इति समाधीयते तर्हि पुनराशङ्का न च भगवदिच्छायाः सकलविषयिण्याः शक्तित्वस्वीकारे घटपदबोद्धव्यत्वप्रकारक इच्छायाः पटे अपि सत्त्वात् घटपदवाच्यत्वस्य अतिप्रसङ्गः इति सम्यक् इदानीं भवद्भिः किमुक्तम् अस्मात् पदात् अयमर्थो बोद्धव्यः इति ईश्वरेच्छा एव शक्तिः इत्युक्तं तर्हि अस्य अर्थः कः एतत् पदजन्यत्व जन्यबोधविषयत्वप्रकारक ईश्वरेच्छीया विशेष्यता यत्र अस्ति तदेव एतत्पदवाच्यः इत्युच्यते पुनः शृण्वन्तु एतत्पदजन्यबोध विषयत्व एतत्पदजन्यबोधविषयः भवतु अयमर्थः एतत्पदजन्यबोधविषयो भवतु इत्येव खलु अस्मात् पदादयमर्थो बोद्धव्यः इत्यस्य अर्थः तर्हि एतत्पदजन्यबोधविषयत्वप्रकारकेश्वरेच्छीया विशेष्यता इत्युक्तम् तर्हि अत्र आशङ्का का इत्युक्तौ इदं सर्वम् अनुक्त्वा केवलम् ईश्वरेच्छा इत्युक्तं शक्तिः नाम ईश्वरेच्छा सकलविषयिणी सर्वज्ञत्वादीश्वरस्य तर्हि तत्र घटपदविषयकः घटपदजन्यबोधविषयत्वमपि ईश्वरेच्छायां विषयः पटः अपि विषयः घटः इव तर्हि किं जातम् ईश्वरेच्छा विषयत्वं घटपदजन्यबोधविषयत्वम् ईश्वरेच्छीय विषयत्वं यत् घटे अस्ति तत् पटे अपि अस्ति तर्हि पटेपि अस्ति चेत् तर्हि पटे घटपदवाच्यत्वप्रसङ्गः इति तत्तु नेष्यते पटः घटपदवाच्यः इति स्यात् किन्तु तथा तु नास्ति तर्हि कथं वा प्रकृते ईश्वरेच्छा शक्तिः इति वक्तुं शक्यते इति आशङ्का आशङ्कायां तत्र उच्यते एवमेव तावदेव न किञ्च
गंगायां घोषः इत्यत्र तत्र अन्वयानुपपत्या गंगा नाम प्रवाह विशिष्टा नदी तत्र घोषस्य वर्तमानत्वं न संभवति इत्यतः तत्र लक्षणा इति स्वीक्रियते गंगा तीरे लक्षणा स्वीक्रियते किंतु लक्षणा इति स्वीक्रियते यदा शक्तिः न संभवति तदानीमेव खलु लक्षणा इति इदानीम् ईश्वरेच्छा सकल विषयिणी यथा गंगा विषयिणी ईश्वरेच्छा तद्वदेव तीर विषयिणी अपि भवितुम् अर्हति तर्हि ईश्वरेच्छा विषयत्वं तत् तीरे अपि अस्ति इत्यतः शक्त्या एव तीरस्यापि तत्र बोधोपपत्तौ पुनः तदुपपत्त्यर्थं लक्षणा शक्तिं किं निरासे शक्तिं अस्वीकृत्य लक्षणापर्यन्तानुधावनं यर्थम् इति लक्षणा मात्रोच्छेद प्रसङ्गः सर्वत्रापि अन्वयानुपपत्त्या वा तात्पर्यानुपपत्त्या वा लक्षणा स्वीक्रियते इत्युच्यते किन्तु इदानीं सर्व सकल विषयिणी ईश्वरेच्छा सकल पदार्थेषु च इच्छा विषयत्वस्य सत्वात् सर्वेषां पदानां सर्वपदवाच्यत्व संभवेन लक्षणा मात्रोच्छेद प्रसङ्गः इति अत्र उच्यते एवं गंगापदजन्य बोध गंगापदजन्य बोध विषयत्व प्रकारक इच्छायाः तीरे अपि सत्वेन शक्त्या एव तद्बोध संभवे नाम तीरबोध संभवे लक्षणोच्छेदाप लक्षणोच्छेद आपत्तिः इति इति वाच्यम् इति चेत् तथा न यतः तत्तत्पदवाच्यकत्वं तत्तत्पदजन्यबोध विषयत्वप्रकारतानिरूपित ईश्वरेच्छीय विषयतावत्त्वम् इति इदानीं पश्यन्तु तत्तत्पदवाच्यत्वं कुत्र संभवति घटपदवाच्यकत्वं घटपदार्थे अस्ति इत्यस्य कोऽर्थः इत्युक्तौ घटपदजन्यबोध विषयत्वनिष्ठ ईश्वरेच्छानिरूपित प्रकारतानिरूपित विशेष्यतावत्त्वं यत्र तत्रैव घटपदवाच्यत्वम् इति व्यवहारः नाम अत्र किं कृतम् इदानीं घटपदजन्यबोध विषयत्वनिष्ठा या प्रकारता किमीया प्रकारता नाम किं विषयिणी किं निरूपिता इयं प्रकारता ईश्वरेच्छानिरूपिता इयं प्रकारता तादृशप्रकारतानिरूपित विशेष्यता यत्र विद्यते तदेव स एव पदार्थः तत्पदवाच्यः इति भवति तर्हि घटपदजन्यबोध विषयत्वनिष्ठप्रकारतानिरूपिताया ईश्वरेच्छीया विशेष्यता सा पटपदार्थे नास्ति एवमेव गङ्गापदजन्यबोध विषयत्वनिष्ठ ईश्वरेच्छीय प्रकारतानिरूपिता विशेष्यता सा तीरे नास्ति इत्यतः एव पटस्य घटपदवाच्यत्वापत्तिर्वा तीरस्य गङ्गापदवाच्यत्वापत्तिर्वा नास्ति इत्यतः लक्षणामात्रोच्छेदप्रसङ्गः अपि न सम्भवति इति अत्र उच्यते तदेव पुनः एकवारं पठामि यतः तत्तत्पदवाच्यत्वं तत्तत्पदजन्यबोध विषयत्वप्रकारतानिरूपण श्रूयते हलो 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 तर्हि किं क्रियते इदानीं घटपदजन्य बोधविषयत्वनिष्ठप्रकारतानिरूपिता विशेष्यता ईश्वरेच्छीया विशेष्यता घटपदार्थे अस्ति इदमेव तर्हि इदमेव घटपदवाच्यत्वं तदा एव घटपदवाच्यत्वम् अथवा अन्यथापि उच्यते इच्छावत्त्वम् ईश्वरेच्छावत्त्वमेव घटपदार्थे घटपदवाच्यत्वं नाम केन सम्बन्धेन घटपदजन्यबोध विषयत्वनिष्ठप्रकारतानिरूपित विशेष्यता सम्बन्धेन ईश्वरेच्छा यत्र विद्यते तत्रैव घटपदवाच्यत्वम् इति सम्भवति इत्यप्युच्यते किमपि नास्ति इदानीं पूर्वोक्तः सर्वोऽपि विषयः सम्बन्धतया प्रवेशितः इति इदमेव नाम स्वजन्यबोध विषयत्वनिष्ठप्रकारतानिरूपित ईश्वरेच्छीय विशेष्यतावत्त्वं तत्पदवाच्यत्वं तत्पदवत्त्वं तस्मिन् पदार्थे इदानीं पदस्य पदार्थेन सह कः वस्तुगत्या सम्बन्धः सर्वदा उच्यते पदपदार्थयोर्मध्ये विद्यमानसम्बन्धः शक्तिः इत्युच्यते तर्हि घटपदार्थयोः मध्ये पदपदार्थयोर्मध्ये कः सम्बन्धः इत्युक्तौ अयमेव सम्बन्धः स्वजन्यबोध विषयत्वनिष्ठ
प्रकारतानि रूपित ईश्वरेच्छीय विशेष्यता एव घटपदस्य घटपदार्थेन सह सम्बन्धः न ईश्वरेच्छायां घटपदमपि विषयः घटपदार्थोपि विषयः मनयोर्मध्ये केन सम्बन्धेन विषयः स्वजन्यबोध विषयत्वनिष्ठ प्रकारतानि रूपिता विशेष्यता इति अयनयोर्मध्ये विद्यमानः सम्बन्धः तर्हि ईश्वरेच्छा अपि तत्र मध्ये आगच्छति तर्हि अयमेव सम्बन्धः नाम पदपदार्थयोर्मध्ये तदेव तथा च तादृश घटपदवाच्यत्वस्य पटे असत्वात् नाति प्रसङ्गः नास्ति एवमेव गङ्गापदजन्यत्वस्य बोधांशे बोध विषयत्वस्य च तीरांशे स्वातन्त्र्येण भानम् ईश्वरेच्छायामुपेयते उपेयते तर्हि किं जातं गङ्गापदजन्यत्वं बोधे अस्ति गङ्गापदजन्यः तीरविषयकः बोधः भवति एवमेव ईश्वरेच्छायां तीरमपि कदाचित् विषयो भवति वा न वा तीरपदा तीरबो तीरो बो तीरं बोद्धव्यम् इत्याकारके ईश्वरेच्छा सम्भवति इत्यतः ईश्वरेच्छा विषयत्वं तीरे अस्ति किन्तु किं नास्ति तत्र यथा स्मरन्ति चेत् प्रमालक्षणे भ्रमलक्षणे च तदवन्निष्ठविशेष्यता निरूपिततन्निष्ठप्रकारतानिरूपकत्वं तदभाववन्निष्ठविशेष्यता निरूपिततन्निष्ठप्रकारतानिरूपकत्वमिति प्रकारताविशेष्यतयोर्मध्ये निरूप्यनिरूपकभावसम्बन्धः अपेक्षते इत्युक्तं तद्वदेव प्रकृतेऽपि ईश्वरेच्छीयविशेष्यतायाः पदजन्यबोधविषयत्वनिष्ठप्रकारतायाः अपि मध्ये प्रकारतयोर्मध्ये तत्र निरूप्यनिरूपकभावसम्बन्धः यदा निवेश्यते तदा गङ्गापदजन्यबोधविषयत्वनिष्ठ ईश्वर प्रकारतानिरूपित ईश्वरेच्छीयविशेष्यता इति यदा तत्र निरूप्यनिरूपकभावघटिततया उच्यते तदा तीरे तादृशसम्बन्धः न सम्भवति गङ्गापदजन्य गङ्गापदसम्बन्धः न सम्भवति इत्यतः न हि गङ्गापदात् शक्त्यैव तीरस्य बोधोऽपि भवितुमर्हति इति वक्तुं शक्यते इत्याशयः जातं विषकलिततया भानसम विषकलितस्थले तदेव उच्यते ईश्वरेच्छायाम् उपेयते इत्थञ्च विषकलितभानस्थले निरूप्यनिरूपकभावापन्नविषयतायाः अभावेन निरूप्यनिरूपकभावापन्नयोः ईश्वरेच्छीयविशेष्यतप्रकारविशेष्यत्वप्रकारत्वयोः मध्ये सम्बन्धः नास्ति निरूप्यनिरूपकभावसम्बन्धस्य अभावात् अभावेन गङ्गापदजन्यत्वप्रकारतानिरूपितबोधविषयतानिरूपितविषयत्वप्रकारतानिरूपितविशेष्यतासम्बन्धेन इच्छा सत्त्वस्य तीरे असत्त्वेन न क्षतिरिति सङ्क्षेपः अत्र इतोपि किञ्चित् इतोपि विषकल किं विवृतं विवरणं दत्तमत्र किमिति गङ्गापदजन्यबोधविषयः भवतु गङ्गा भवतु इति साधारणतया एकाम् इच्छां स्वीकुर्मः अस्याम् इच्छायां के के विषयाः गङ्गापदं जन्यत्वं बोधः विषयता इति एते सर्वेपि तत्र इच्छायां विषयाः भवन्ति तर्हि किं जातं गङ्गापद किं गङ्गापदजन्यत्वनिष्ठापि प्रकारता भवति तादृशप्रकारतानिरूपिता बोधनिष्ठा विषयता तादृशविषयप्रकारता तादृशप्रकारता निरूपिता या विषयत्वनिष्ठा प्रकारता यतः बोधविषयः भवतु इत्युच्यते अतः विषयत्वमपि तत्र विषयः तर्हि विषयत्वनिष्ठा ईश्वरेच्छीया प्रकारता तादृशप्रकारता निरूपिता विशेष्यता पदार्थनिष्ठा नाम पदजन्यत्वनिष्ठप्रकारतानिरूपितबोधनिष्ठप्रकारतानिरूपितविषयत्वनिष्ठप्रकारतानिरूपिता विशेष्यता पदार्थे एता सर्वापि प्रकारता विशेषताः किं निरूपिताः ईश्वरेच्छा निरूपिताः स्वीक्रियन्ते एतादृशसम्बन्धस्तु गङ्गापद पदादिनिरूपितसम्बन्धस्तु तीरपदार्थे नास्ति इत्यतः एव गङ्गापदवाच्यत्वं तीरे सम्भवति इत्यापत्तिरपि नास्ति इत्यतः ईश्वरेच्छायाः शक्तित्वस्वीकारे न काप्यापत्तिः इति ईश्वरेच्छैव शक्तिः इति अत्र उच्यते।